इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। भारतेन अन्ताराष्ट्रिय मुद्राकोषाय उक्तं यत् सः पाकिस्तानाय दीयमानायाः वित्तीय सहायतायाः विषये पुनर्विचारं कुर्यात्। रक्षामन्त्री राजनाथ सिंहः अवोचत् यत् पाकिस्तानाय आर्थिक सहायता प्रदानस्य अर्थः आतङ्कवादी गतिविधिभ्यः धनोपलब्धता एव वर्तते। देशस्य शीर्ष प्रमुख वाणिज्य समवायाः तुर्की अजरबैजान देशयोः सह यात्रां पर्यटनं च समेत्य सर्वविध व्यापार बहिष्कारस्य निर्णयं कृतवन्तः। तोमरक्षेपकः नीरज चोपड़ा अद्य कतरस्य दोहायां प्रथम डायमण्ड लीग इति स्पर्धायां क्रीडिष्यति। अपि च बीसीसीआई इति भारतीय क्रिकेट नियामकाभिकरणेन इंग्लैंड देशेन सह आगामि शृङ्खलायै महिला क्रिकेट दलस्य घोषणा कृता। अथ वार्ताः विस्तरेण। भारतेन उक्तं यत् अन्ताराष्ट्रिय मुद्राकोषेन पाकिस्तानाय दीयमानायाः वित्तीय सहायतायाः विषये पुनर्विचारः करणीयः। गुजरातस्य भुजस्थले वायुसेनास्थानके सैनिकान् सम्बोधयन् रक्षामन्त्री राजनाथ सिंहः अवोचत् यत् अस्याः वित्तीय सहायतायाः बृहद्भागः पाकिस्तानेन आतङ्कवादस्य संरचनायां प्रयोक्ष्यते। अधुना पाकिस्तानाय कीदृशी अपि आर्थिक सहायता प्रदानस्य अर्थः आतङ्कवादी गतिविधिभ्यः धनोपलब्धता एव वर्तते। IMF द्वारा जो कि एक इंटरनेशनल ऑर्गेनाइजेशन है, उसके द्वारा इनडायरेक्ट फंडिंग इसे नहीं माना जाएगा। मैं दुनिया के लोगों के सामने यह सवाल रखना चाहता हूं कि आज के समय में पाकिस्तान को किसी भी तरह की आर्थिक सहायता टेरर फंडिंग से कम नहीं है। भारत यही चाहेगा कि IMF पाकिस्तान को अपनी $1 बिलियन की असिस्टेंस पर वह पुनर्विचार करे और आगे भी किसी भी तरह की सहायता देने से IMF परहेज करे। रक्षामन्त्री राजनाथ सिंहः सिन्दूराभियाने भारतीय वायुसेनायाः त्वरित निर्णायक कार्याचरणस्य प्रशंसा कुर्वन् अवदत् यत् अनेन देशे विदेशे च समेऽपि भारतीयाः गौरवान्विताः। वायुसेनायै पाकिस्ताने स्थितातङ्कवाद संरचनायाः समाप्तये केवलं 23 निमेषाः एव पर्याप्ताः आसन्। रक्षामन्त्री अवोचत् यत् अनेन अभियानेन आतङ्कवादं विरुध्य कठोर सन्देशः प्रदत्तः, अथ च भारतस्य सैन्यशक्तिः सन्नद्धता च प्रदर्शिता। अपि च सिन्दूराभियाने भारतीयसेनया न केवलं शत्रुषु स्वस्य वर्चस्वं स्थापितम्, अपितु शत्रूणां नाशः अपि विहितः। ऑपरेशन सिंदूर में भारतीय वायुसेना ने जो प्रभावी भूमिका निभाई है, उसकी सराहना इस देश में ही नहीं बल्कि दुनिया के दूसरे देशों में भी हो रही है। आपके इस ऑपरेशन में न केवल दुश्मनों को डोमिनेट किया है आपने, बल्कि उन्हें डेसिमेट करने में भी कामयाबी हासिल की है। आतंकवाद के खिलाफ चलाए गए इस अभियान को नेतृत्व हमारी एयरफोर्स ने ही किया, जिसने अपने शौर्य, पराक्रम और प्रताप से आसमान की नई और बुलंद ऊंचाइयों को भी छू लिया है। देशस्य 25,000-तोप्यधिकाः शीर्षप्रमुखाः वाणिज्यनेतारः तुर्की अजरबैजान देशयोः सह यात्रां पर्यटनं च समेत्य सर्वविध व्यापार बहिष्कारस्य निर्णयं कृतवन्तः। अद्य नवदिल्ल्याम् अखिल भारतीय व्यापार परिसंघेन आहूते राष्ट्रव्यापारिणी सम्मेलने एषः निर्णयः स्वीकृतः। एकस्मिन् वक्तव्ये CAIT इत्यनेन उक्तं यत् यदा भारतं संवेदनशीलं गम्भीरं च राष्ट्रियसुरक्षास्थितिं सम्मुखीकरोति स्म, तस्मिन् समये तुर्की अजरबैजान देशाभ्यां पाकिस्तानस्य पूर्णसमर्थनं कृतम्। सद्यः एव कृतस्य वृत्तेः प्रतिक्रियारूपेण एषः सङ्कल्पः भारतेन स्वीकृतः। तत्र उक्तं यत् भारतीय व्यापार समुदायः एतत् विश्वासघातरूपेण पश्यति। विशेषतः पूर्वं सङ्कटस्थितौ भारतेन द्वयोः देशयोः कृते मानवीयं कूटनीतिकं च समर्थनं प्रदत्तम्। सभां सम्बोधयन् CAIT इत्यस्य महासचिवः संसत्सदस्यः च प्रवीण खण्डेलवालः अवदत् यत् दुर्भाग्यं यत् भारतस्य सद्भावनायाः, सहायतायाः, सामरिकसमर्थनस्य च लाभं प्राप्तवन्तौ तुर्की अजरबैजान देशौ अधुना पाकिस्तानस्य साहाय्यं कृतवन्तौ।
सः अवदत् यत् तयोः स्थितिं न केवलं भारतस्य सार्वभौमत्वं राष्ट्रहितं च आहतं करोति अपितु 24 कोटि भारतीयानां भावनानां प्रत्यक्षतया अपमानं करोति। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य संस्कृतविदुषे जगद्गुरु रामभद्राचार्याय 23+2000 कृते नवदिल्ल्यां 58तमं ज्ञानपीठपुरस्कारं प्रदत्तवती। जगद्गुरु रामभद्राचार्यः प्रख्यातः उर्दू कविः गीतकारः गुलजारः च अस्य प्रतिष्ठित पुरस्काराय चितौ स्तः। साहित्यक्षेत्रे उत्कृष्टयोगदानाय प्रख्यातजनाः अस्मिन् पुरस्कारेण सम्मानिताः सन्ति। अस्मिन् अवसरे प्रवदन् राष्ट्रपतिः उभयोः अभिनन्दनं कृतवती। भारतीय ज्ञानपीठ इन दो शब्दों में भारत भूमि में विकसित ज्ञान तथा सृजन की परंपराओं की मूलभूत एकता व्यक्त होती है। ये एकता पूरी भारत में व्याप्त भावनात्मक, सांस्कृतिक और साहित्यिक एकता की अभिव्यक्ति है। भारत की सभी भाषाओं के साहित्य में भारत की मिट्टी की महक होती है। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। निर्वाचनायुक्तः डॉक्टर विवेक जोशी आगामी बिहार विधानसभा निर्वाचनानां सज्जतां समीक्षितुं गतदिने 4 दिवसीय बिहार यात्रायां प्रतिष्ठितः। निजयात्रावधौ असौ व्यवस्थां, मतदातृभ्यः सौविध्यान्, सुरक्षास्थितिं च ज्ञास्यति। सममेव असौ ईवीएम यन्त्राणां प्रथमस्तरीय निरीक्षणम् अपि अवलोकयिष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी च सिक्किमस्य जनान् तेषां राज्यदिवसावसरे शुभकामनाः प्रदत्तवन्तौ। सामाजिक सञ्चारपटले राष्ट्रपतिना मुर्मुवर्यया उक्तं यत् सिक्किमः स्वस्य असीम प्राकृतिकसुन्दरतायै, समृद्ध सांस्कृतिकरिक्थायै, जनानाम् उत्साहाय च व्यापकरूपेण प्रशंसितो वर्तते। राष्ट्रपतिना उक्तं यत् राज्येन भारतस्य सर्वाधिक पर्यावरणं प्रति जागरूक राज्यरूपेण प्रकृत्या सह सामञ्जस्यपूर्ण सह अस्तित्वं प्रदर्शयिता सतत विकासस्य उल्लेखनीयो उदाहरणानि उपस्थापितानि। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् सिक्किमः शान्त, सुन्दरता, समृद्ध सांस्कृतिक परम्पराणाम् अथ परिश्रमी जनैः सह सम्बद्धः अस्ति। सामाजिक सञ्चारपटले श्रीमोदी अवोचत् यत् राज्येन विविधेषु क्षेत्रेषु प्रगतिः कृता। तेन इदमपि उक्तं यत् अयम् अवसरः अतोऽपि विशिष्टः अस्ति, यतोहि सिक्किमस्य स्थापनायाः 50तमः वर्षः अस्ति। प्रधानमन्त्रिणा राज्यस्य नागरिकाणां समृद्धेः कामना कृता। केन्द्रीय गृहमन्त्री अमित शाह अद्य उक्तवान् यत् सिन्दूराभियानं प्रधानमन्त्रिणः नरेन्द्र मोदिनः दृढराजनैतिकेच्छायाः, गुप्तचरविभागानां समीचीनसूचनायाः, अस्माकं त्रयाणां सैन्यबलानाम् अचूकप्रहारक्षमतायाः च अद्वितीयं प्रतीकम् अस्ति। अद्य राजधान्यां नवदिल्ल्यां समेकितगुप्तसूचना प्रसारयितुं नूतन बहुविभागीय केन्द्रस्य उद्घाटनानन्तरम् एतत् अवदत् गृहमन्त्री। भारतस्य द्विवारम् ओलम्पिक स्पर्धायां पदकविजेता, विश्वविजेता च तोमरक्षेपकः नीरज चोपड़ा कतरस्य दोहायां प्रथम डायमण्ड लीग इति स्पर्धायाम् अद्य क्रीडिष्यति। बीसीसीआई इति भारतीय क्रिकेट नियामकाभिकरणेन इंग्लैंड देशेन सह आगामि श्रृंखलायै महिला क्रिकेट दलस्य घोषणा कृता। जून मासस्य 28 दिनात् जुलाई मासस्य 22 दिनाङ्कं यावत् भारतीयदलं तत्र 25-20 तिस्रः एकदिवसीय स्पर्धाः च खेलिष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। भारतेन अन्ताराष्ट्रिय मुद्राकोषाय उक्तं यत् सः पाकिस्तानाय दीयमानायाः वित्तीय सहायतायाः विषये पुनर्विचारं कुर्यात्। रक्षामन्त्री राजनाथसिंहः अवोचत् यत् पाकिस्तानाय आर्थिक सहायता प्रदानस्य अर्थः आतङ्कवादी गतिविधिभ्यः धनोपलब्धता एव वर्तते। इति वार्ताः।